इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। गृहमन्त्रिणा अमितशाहेन मादकद्रव्यपरकं संकटं सम्मुखीकर्तुं केन्द्रराज्ययोः समन्वयस्य आह्वानं कृतं। प्रोक्तञ्च मादकमुक्तभारताभियानं साम्प्रतं 270,300 जनपदेषु प्रचलति। केन्द्रीय कृषिमन्त्रिणा शिवराजसिंह चौहानेन घोषितं यत् भारतेन 25,226 वर्षाय च रबी खाद्यान्न उत्पादनस्य च लक्ष्यं 62,300.50 मिलियन टन परिमितं निर्धारितम्। उत्तराखण्ड राज्यस्य कतिचित् स्थलेषु तीव्रवृष्ट्या सामान्य जीवनं बाधितं। विभागेन देहरादून, नैनीताल, चम्पावत जनपदेभ्यः तीव्रवृष्ट्याः ऑरेंज अलर्ट सञ्चेतना प्रसारिता। अमेरिकायां भारतस्य राजदूतः विनय मोहन क्वात्रा इत्येषः इसरो नासा सहभागितां भारत अमेरिका सहयोगस्य प्रमुखस्तम्भेषु अन्यतमास्ति इति प्रोक्तवान्। अपि च भारतदलस्य स्मृति मन्धाना महिला क्रिकेट एकदिवसीय स्पर्धायां शीर्षस्थानं प्राप्तवती। अथ वार्ताः विशदीकृत्य। केन्द्रीय गृहमन्त्री अमितशाहः अद्य नवदिल्ल्यां राज्यानां केन्द्रशासितप्रदेशानां च मादकपदार्थ निरोधक कार्यबलस्य प्रमुखाणां द्वितीय राष्ट्रिय सम्मेलनस्य उद्घाटनम् अकरोत्। अस्मिन् सम्मेलने 36 राज्यानां केन्द्रशासितप्रदेशानां च मादकपदार्थ निरोधक कार्यबलस्य प्रमुखानतिरिच्य अन्य सर्वकारीय विभागानां हितधारकाः अपि भागं गृह्णन्ति। अत्रावसरे श्रीशाहः प्रोक्तवान् यत् सम्प्रति देशस्य 270,300 जनपदेषु मादकमुक्त भारताभियानं प्रचाल्यते। एक त्रिकोणीय रणनीति के तहत हमने कदम उठाने पड़ेंगे। ड्रग की सप्लाई चेन के लिए हमारा रूथलेस अप्रोच होना चाहिए, डिमांड रिडक्शन में एक स्ट्रेटेजिक अप्रोच होना चाहिए और हार्म रिडक्शन में ह्यूमन अप्रोच होना चाहिए। ये तीनों अप्रोच के साथ एंटी नार्कोटिक्स टास्क फोर्स ने आगे बढ़ना चाहिए। केन्द्रीय कृषि कृषक कल्याण मन्त्रिणा शिवराज सिंह चौहानेन घोषितं यत् 25,200 वर्षात् 26,200 वर्षपर्यन्तं रवि ऋतोः कृते खाद्यान्न उत्पादनस्य राष्ट्रिय लक्ष्यं 62,300.50 मिलियन टन परिमितं निर्धारितमस्ति। तेन प्रोक्तं यत् कृषि रवि अभियानस्य 25,200 तमोपरि राष्ट्रिय सम्मेलनावधौ राज्यकृषिमन्त्रिभिः सह चर्चायाः अध्यक्षतानन्तरं नवदिल्ल्यां वार्ताहरस्य सम्मेलने एषा घोषणा समभवत्। उत्तराखण्ड प्रदेशस्य विविधेषु जनपदेषु तीव्रवृष्ट्या सामान्य जनजीवनम् अतिशयेन बाधितम्। पर्वतीय प्रदेशेषु भूस्खलनकारणात् अनेके मार्गाः अवरुद्धाः सन्ति। प्रदेशस्य प्रमुखनद्यः सामान्यस्तरात् उपरि प्रवहन्ति। राजधान्यां देहरादून नगरे गतरात्रौ तीव्रवृष्टिकारणात् सहस्रधारा करलीगाढ क्षेत्रे अनेक गृहाणि ध्वस्तानि जातानि। लोकप्रिय पर्यटनस्थलं सहस्रधारायामपि महती क्षतिः समजायत। ऋतुविज्ञान विभागेन अद्य देहरादून, नैनीताल, चम्पावत जनपदेषु तीव्रवृष्ट्याः ऑरेंज अलर्ट इति सञ्चेतना प्रसारिता। सहैव अन्येषु क्षेत्रेषु अतिवृष्टेः सञ्चेतना प्रदत्ता। अमेरिकायां भारतस्य राजदूतः विनय मोहन क्वात्रा इत्येषः भारतीय अंतरिक्ष अनुसन्धान संस्थानस्य राष्ट्रिय वैमानिकी अंतरिक्ष प्रशासनस्य च मध्ये दीर्घफलदायिनीं च अंतरिक्ष सहभागितां रेखाङ्कितवान्। सहैव सः प्रोक्तवान् यत् इयं सहभागिता भारत अमेरिका सहयोगस्य प्रमुखस्तम्भेषु अन्यतमास्ति। वाशिंगटन नगरे भारत अमेरिका अंतरिक्ष सहयोग कार्यक्रमे असौ प्रोक्तवान् यत् चन्द्रयान अभियानम्, आर्टेमिस सहयोगः, निसार प्रक्षेपणं समेत्य विभिन्न अभियानानां माध्यमेन अयं संयोगः वर्धितः। सः उक्तवान् यत् भारतदेशः 28,200 वर्षात् 35,200 वर्षं यावत् मानवयुक्तचन्द्राभियानं सहैव अन्तरिक्षस्थानकस्य च योजनां संकल्पयति। अस्मिन् अभियाने नासा समवायः प्रमुखः सहभागी भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य केन्द्रीयमन्त्रिणः मनसुख माण्डविया इत्यस्य लेखः सामाजिकपटले प्रकाशितः।
अस्मिन् सन्देशे सबका साथ सबका विकास, सबका विश्वास, सबका प्रयास इत्येषः घोषः जनजीवनस्य अङ्गं जातम् इत्यपि समुल्लिखितम्। लेखे निर्दिष्टं यत् विद्युत् मौलिक अधिकारः जातः, कल्याणप्रदलाभाः साक्षात् प्रदीयन्ते, मूलभूत संरचनायाः योजना डिजिटल समन्वयेन निर्मीयते इति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। अखिले हि विश्वे अद्य विश्व ओजोन दिवसः आचर्यते। अस्य दिवसस्य उद्देश्यं तावत् पृथिव्यां जीवनस्य संरक्षणे ओजोन स्तरस्य महत्वपूर्ण भूमिकायाः विषये जनाः जागरूकाः भवेयुः इति वर्तते। अवसरेऽस्मिन् नवदिल्ल्याम् आयोजिते एकस्मिन् कार्यक्रमे वीडियो सन्देशे केन्द्रीय पर्यावरण वन जलवायु परिवर्तन मन्त्री भूपेन्द्र यादवः प्रोक्तवान् यत् भारतं शीतलन कार्ययोजनायाः क्रियान्वयनेन विश्वस्मिन् अन्यतमं स्थानं भजते। श्री यादवः अवदत् यत् भारतेन हाइड्रोफ्लोरोकार्बन इत्यस्य उत्पादने उपयोगे च 67.5% यावत् न्यूनीकरणे साफल्यम् अधिगतम्। दिल्ल्याः मुख्यमन्त्री रेखागुप्ता अद्य नवदिल्ल्यां महिलानां कृते समर्पितस्य एशिया महाद्वीपस्य प्रथमस्य कर्करोगकेन्द्रस्य अपोलो एथीना इत्यस्य उद्घाटनम् अकरोत्। सा प्रोक्तवती यत् महिलानां स्वास्थ्यक्षेत्रे अपोलो अथीना केन्द्रं महत्वपूर्णं स्थानम् आविष्करोति। श्रीमती गुप्ता अवदत् यत् एतेन न केवलं दिल्ल्याः महिलाः अपितु देशस्य विश्वस्य च महिलाः अपि उपकृताः भविष्यन्ति। आज हेल्थ केयर सेक्टर में एक माइलस्टोन वर्क यहाँ हुआ है, अपोलो एथीना, जो कि वुमेन हेल्थ केयर में एक बड़ा काम है। पूरे एशिया का सबसे पहला महिलाओं के लिए कैंसर ट्रीटमेंट का इंस्टीट्यूशन जो कि दिल्ली में अपोलो ने नया शुरू किया है। इससे न केवल दिल्ली की बल्कि पूरे देश की और पूरे वर्ल्ड की महिलाओं को मदद मिलने वाली है। स्वास्थ्य मंत्री जगत प्रकाश नड्डा सबलं प्रोक्तवान् यत् मेडटेक क्षेत्रं भारते स्वास्थ्य परिवर्तनस्य प्रमुखः स्तम्भः वर्तते। श्री नड्डा इत्यमुना नवदिल्लीतः वीडियो सन्देशमाध्यमेन 11तमस्य एशिया पैसिफिक मेडटेक फोरम इत्यस्य उद्घाटनसत्रं सम्बोधयता एतत् प्रोदीरितम्। तेन अस्य क्षेत्रस्य विस्तृतक्षेत्रं प्रकाशितम्। तत्र तावत् निदानम्, उन्नतोपकरणानि, डिजिटल स्वास्थ्यम्, एआई सञ्चालित समाधानानि सम्मिलितानि सन्ति। अनेन स्वास्थ्य सौविध्यं प्रत्येकस्मै नागरिकाय सुलभतरं, मितव्ययी च भविष्यति। मॉरिशस देशस्य प्रधानमन्त्री नवीन चन्द्र रामगुलामः अद्य नवदिल्ल्याः राष्ट्रपति भवने राष्ट्रपति द्रौपदी मुर्मू वर्यया सह अमिलत्। राष्ट्रपतिना द्रौपदी मुर्मू इत्यनया सामाजिक पटले एकस्मिन् सन्देशे विश्वासं प्रकटितं यत् प्रधानमन्त्रिणः रामगुलामस्य व्यापक नेतृत्व अनुभवेन भारत मॉरिशस देशयोः दीर्घकालिक द्विपक्षीय सम्बन्धः अधिकं सुदृढं भविष्यति। प्रधानमन्त्री रामगुलामः उपराष्ट्रपतिना सीपी राधाकृष्णन् इत्यनेन सह मिलितवान्। मॉरिशस देशस्य प्रधानमन्त्री अद्य स्वीयाम् 8 दिवसीय भारतयात्रां समापयिष्यति। संयुक्त राष्ट्र अन्वेषण आयोगेन आरोपितं यत् इस्राएल देशेन गाजा क्षेत्रे फिलिस्तीन जनान् विरुध्य नरसंहारः कृतः। प्रतिवेदने प्रमाणितं यत् अन्ताराष्ट्रिय विध्यन्तर्गतं नरसंहारस्य 5 घटनाक्रमेषु 4 घटनाः 23-2000 वर्षात् अनन्तरं दुरापन्नाः। 23-2000 वर्षस्य अक्टूबर मासस्य 7 दिनाङ्के फिलिस्तीनी सशस्त्र समूहस्य आतंकवादी आक्रमणस्य प्रत्युत्तररूपेण इस्राएल सेनया गाजा प्रदेशे अभियानम् इदम् आरब्धम्। भारतदलस्य स्मृति मन्धाना महिला क्रिकेट एकदिवसीय स्पर्धायां शीर्षस्थानं पुनः प्राप्तवती। तया रविवासरे ऑस्ट्रेलिया दलं विरुध्य क्रिकेट श्रृंखलायाः प्रथमद्वन्द्वे उत्कृष्टम् अर्धशतकं संस्थाप्य इंग्लैण्ड देशस्य नेट साइवर ब्रंटम इत्येषा पृष्ठे परित्यक्ता। इति वार्ताः।